नमस्तु सूर्याय सहस्रभानवे नमस्तु वैश्वानरजातवेदसे त्वमेव चार्य प्रतिगुह्न देवो देवादिदेवाय नमो नमस्ते। नमो भगवते तुभ्यं नमस्ते जातवेदसे दतमर्घ्यमया भानतुं गृहाण नमस्तु ते। एहि सूर्य सहस्रंशु तेजरासि जगत्पति अनुकम्पायमं देवो गृहाणार्घ्यो नमस्तु ते। सर्वदेवाधिदेवाय आदिव्याधिविनाशिने इदं गृहाण मे देवो सर्वव्याधिविनश्यतु। नमो सूर्याय शन्ताय सर्वरोगविनाशिने समर्पितफलदत्त्वा प्रसीद परमेश्वर। सर्वसङ्कटदारिद्र्य शत्रुनाशय नाशय सर्वलोकैक विश्वात्मा सर्वात्मा सर्वदर्शक। नमो भगवते सूर्य सर्वरोगान् विखण्डय आयुरारोग्यमोक्षर्य देहि देव नमस्तुते। ह्रीं क्षमार्तण्डभैरवाय प्रकाशक्तिसहिताय भगवन् सूर्यनारायणाय एष अर्घ्यं स्वाहा। नूतनं भो धरचारुमूर्ति हे कुन्ति पञ्चतनया विहन्त हे विप्रदामोदरमुक्तिदाता निराश्रय मां जगदीश रक्ष निराश्रय मां जगदीश रक्ष निराश्रय मां जगदीश रक्ष।